स्नानं समर्पयामि पुष्पवेतं समर्पयामि श्रीपरिमलश्रीचन्दनं धारयामि अलङ्कनाथं पुष्पमालिकां समर्पयामि पुष्पपूजयामि ओम श्री हेमलमये नमः ओम गंगेय नमः ओम विष्णुपादसर्वोदयाय नमः हरिवल्लभाय नमः हिमाचलनियततनयाय नमः गिरिमण्डलयाम्ये नमः तारकार्दयाम्ये नमः सगरात्मजातकाय नमः सरस्वती संयुक्तकाय नमः सुघोषाय नमः सिद्धगामिन्ये नमः भाग्यरथ्ये नमः भाग्यरथ्ये नमः भगीरथाय नमः त्रिविक्रमदेवताय नमः दुर्लभगामिन्ये नमः क्षीराय नमः क्षीरवृक्षसमकालाय नमः त्रिलोचननिवासाय नमः नेत्रमसुन्याय नमः त्रिपुरासुरवे नमः जाहवे नागविदवतये नमः नयनानंदाय नमः नागपुत्रिकाय नमः निरज्याय नमः नित्यशुद्धाय नमः ज्ञानजाय प्रस्फुटाय नमः सावित्र्याय नमः सर्ववासाय नमः सागराम समुज्जय नमः विद्युत्सरसे नमः व्यक्ताव्यक्तपदते नमः सत्ये नमः श्रीमत्ये नमः नवलम्बराय नमः आकण्डगुणवासिन्ये नमः कट्टेन्द्रशेखराय नमः मुक्ताकारसल्लाय नमः नीलाम्बरदाय नमः त्रिचिक्निवासाय नमः त्रिविन्ये नमः त्रिगुणात्मकाय नमः संकट अभवन्ये नमः विद्यास्त्रे नमः संकटदुर्गस्तुन्ये नमः अव्यव्याय नमः शीघ्रगाय नमः शरण्ये नमः शिष्येग्राय नमः सौख्याय नमः सकलपूर्णाय नमः भक्तमूलकृताय नमः भवप्रियाय नमः सत्यस्थलस्वरूपिणे नमः स्वस्वरूपिणे नमः प्रेरकालाकारिण्ये नमः ओंकाररूपिण्ये नमः स्वर्गसोपानशरण्ये नमः मोक्षदाय नमः दुर्गान्ये नमः शास्त्रकारिण्ये नमः शिवाय नमः संसारविनाशिन्ये नमः प्रयागाय नमः पापविमोचन्ये नमः शरणागतदेवताय नमः स्मुक्ताय नमः पावन्ये नमः पावनज्ञे नमः ब्रह्मस्वरूपिणे नमः पूर्णाय नमः पुरातनाय नमः पुण्याय नमः पुण्यवान्ये नमः कुलवाचिताय नमः बोधाय नमः त्रिगुणाय नमः जयाय नमः जगन्नाथाय नमः जगन्नाथाय नमः जगन्नाथाय नमः जगत्पदये नमः जनाचिताय नमः जम्बुद्वीपारण्ये नमः जगत्पदये नमः विश्वमात्रे नमः सुताय नमः रम्यवस्ते नमः सौभाग्यनतिवेदाय नमः तत्सये नमो नमः हेम नमो परमेश्वरदेवताभ्यो नमो नमः दिव्यमङ्गलप्रत्यं वेदापरिमलपत्रं पुष्पाणि पूजां समर्पयामि। అది లేదు హారత కూడా ఒక పెద్దదిగా మధ్యలో ఉంటుంది చూడండి, అది కావాలి. అందుకే ఒక పెద్ద తట్ట కావాలి. అది కర్పూరం ఉంది. కర్పూరం అంటే పొగైపోతుంది కదా, మామూలుగా దీపం వచ్చి హారతి ఇద్దామనేసి ఇప్పుడు మారిగా అదైతే ఇది ఒకటే